अथ श्रीश्रीशगुणदर्पणम्। या सुगन्धास्य नासादिनवद्वाराखिलेन या दुराधर्षा सर्वसस्योदयार्थं या करीषिणी या नित्यपुष्टा सर्वाङ्गैः सौन्दर्यादिगुणैरपि ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम्। मातर्लक्ष्मि नमस्तुभ्यं माधवप्रियमानिनि युवां विश्वस्य पितरा वितरेतरयोगिनौ समना किल मातस्त्वममुना ततयोगिनी मम नाथेन नैव स्या विमनाश्च न सत्वये त्वं वेदमानिनी वेदवेद्यः किल स ते प्रियः त्वं मूलप्रकृतिर्देवी स दिव्यपुरुषः किल यस्त्वामुरसि धत्तेऽम्ब कौस्तुभद्युतिभासिते स त्वां नैवाच्युतः सर्वस्यात्यये सत्यपि त्यजेत् देवि त्वं ललनारत्नं देवोऽसौ पुरुषोत्तमः युवां युवानौ सततं युवयोर्नवयोधिकः त्वं पद्मिनी पद्मवक्त्रा पद्माक्षी पद्मविष्टरा पद्मद्वयकरा पद्मकोशाभस्तनशोभना पद्महस्ता पद्मपादा पद्मनाभमनःप्रिया पद्मोद्भवस्य जननी पद्मा च वरवर्णिनी अम्बां पीताम्बरश्रोणीं लम्बालकलसन्मुखीं बिम्बाधरोष्ठीं कस्तूरीजम्बालतिलकां भजे रत्नोद्दीप्तसुमाङ्गल्यसूत्रावृतशिरोधराम् कुण्डलप्रभयोद्दण्डगण्डमण्डलमण्डिताम् कुचकञ्चुकसञ्चारिहारानीकमनोहराम् काञ्चीकिङ्किणिमञ्जीरकङ्कणाद्यैरलङ्कृताम् सुवर्णमण्डपे रत्नचित्रसिंहासनोत्तमे नमामि हरिणा साकमिन्दिरां कृतमन्दिराम् ब्रह्माद्या विबुधः श्रेष्ठा ब्रह्माण्याद्याः सुराङ्गनाः यां पूजयन्ति सेवन्ते सा मां पातु रमा सदा सर्वालङ्कारभरितौ सर्वसद्गुणमण्डितौ शर्वादिसर्वभक्तौघ सर्वसम्पद्विधायकौ सुमुखौ सुन्दरतरौ सुनासौ सुखचित्तनौ सुराराधितपादाब्जौ रमानारायणौ स्तुमः चतुष्कपर्दाया देवी चतुरास्यादिभिः स्तुता चतुर्वेदोदितगुणा चतुर्मूर्तेर्हरेः प्रिया घृतप्रतीकां तां नित्यं घृतपूर्णान्नदायिनीं यथेष्टवित्तदात्रीं च नतोऽस्म्यभयदां श्रियम् वादिराजेन रचितं श्रीश्रीशगुणदर्पणम् इमं स्तवं पठन्मर्त्यः श्रीमान् स्यान्नात्र संशयः इति श्रीवादिराजतीर्थविरचितं श्रीश्रीशगुणदर्पणम्।